विलविलोलकपोलमूल मत्तद्भ्रमद्भ्रमरनादविवृद्धकोपम् ऐरावतामभीममुद्धुतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानां। मद पीने के लिए मंडराने वाले भौरों के नाद से क्रुद्ध ऐरावत के समान विशालकाय मदोन्मत्त हाथी भी जब अपने ध्यान में लीन भक्त को देखता है तो उसका समूचा मद शांत हो जाता है और वह आज्ञाकारी सेवक की भांति आचरण करने लगता है। भगवान चरक आपकी भक्ति में, आपकी पारायण में वो शक्ति है, वो ताकत है, वो महिमा है कि हम सभी वैद्यों को एक अहंकार आ जाता है कि ये बीमारी मेरी वजह से ठीक हुई है, या मैं इतनी इतनी बीमारियों को ठीक करने में महारत हासिल कर चुका हूँ। और फिर ऐसा कोई व्याधि आ जाता है, ऐसा कोई रुग्ण आ जाता है कि वो छोटी सी बीमारी से भी आपके नाक में दम कर देता है। इसका एक मूल कारण होता है अहंकार, दूसरा कारण होता है ग्रंथ को ठीक तरह से समझ न पाना, और तीसरा कारण होता है परम आदर की कमी होना शास्त्र में। तो जब कोई आपकी भक्ति करता है तन्मयता से, विनम्र होकर, अत्यंत भक्तिभाव से और एक अनूठी सोच के साथ, एक प्यारी सी सोच के साथ, एक करुणा भाव के साथ कि उसके सारे रुग्णों का हित हो, उनकी सारी व्याधियां है ठीक हो जाए, तो कुछ इस श्लोक में जैसा वर्णन किया है वैसा होता है। वो व्याधियां जो है वो आज्ञाकारी सेवक की तरह उस वैद्य को शरण कर देती हैं। सादी सादी दवाइयों से, सिंपल सिंपल मेडिसिन से, सिंपल सिंपल लॉजिक से पेशेंट्स बीमारियां ठीक होने लगती हैं। इसका कारण है कि जो विजडम आता है वो कभी अहंकार से नहीं आता है। विजडम आने के लिए आपका अहंकार कम होना पड़ता है, भक्ति की लेवल बढ़ानी पड़ती है। जब ये दोनों चीज़ें हो जाती है तो मन स्थिर हो जाता है, और स्थिर मन कभी भी सही चीज़ से किसी चीज़ का आकलन कर सकता है। तो ये होने के लिए हमने चुना है एक रास्ता पारायण का। चलिए आगे बढ़ाते हैं पारायण की इस कड़ी को। मैं वैद्य मयूर सुराना आपका स्वागत करता हूँ। हमने कल 4 अध्याय तक देख लिए थे विमान स्थान के। आज हम 5वें अध्याय से देखने जाएंगे। हालांकि हमें रोज 4 अध्याय देखने हैं, लेकिन क्योंकि आगे के अध्यायों की श्लोकों की संख्या कम ज़्यादा है थोड़ी, इसलिए हम रोज 4 अध्याय ऐसा न रखकर कभी 2 कभी 5 ऐसे अध्याय भी रख लेंगे, ताकि वो बैलेंस हो जाए और आपको बहुत ज़्यादा समय भी दिन में न देना पड़े पारायण के लिए। तो आइए शुरुआत करते हैं आतुर रक्षा स्तोत्र से। अपना राइट हैंड, उसकी हथेली जो है वो आपके सीने पर रखनी है, हृदय के पास रखना है, और मन में अत्यंत भक्तिभाव से सभी रुग्णों के, सभी जीवों के सुख के लिए कामना करते हुए अंतर्भाव से, तन्मयता से, अत्यंत कारुण्य भाव से इस आतुर रक्षा स्तोत्र का पठन करना है। कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याग्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः। दिक्षु वास्तु निवासाश्च पान्तु त्वां ते नमस्कृताः। पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्या अभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरश्व पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो। एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वां सततं पान्तु दीर्घमायुरावाप्नुहि। पंचमोऽध्यायः। अथातः स्रोतसां विमानं व्याख्यास्यामः इति स्मः भगवान् आत्रेयः। यावन्तः पुरुषे मूर्तिमन्तो भावविशेषास्तावन्त एव अस्मिन् स्रोतसां प्रकारविशेषाः। सर्वे हि भावा पुरुषे न अन्तरेण स्रोतांसि अभिनिर्वर्तन्ते क्षयं वा अपि अभिनिगच्छन्ति। स्रोतांसि खलु परिणामम् आपद्यमानानां धातूनाम् अभिवाहिनी भवन्ति अयन अर्थेन। अपि च एके स्रोतसाम् एव समुदयं पुरुषम् इच्छन्ति सर्वगतत्वात् सर्वसरत्वाच्च दोषप्रकोपन प्रशमनानां न तु एतद् एवं
यस्य हि श्रोतांसि यच्च वहन्ति यच्च आवहन्ति यच्च च अवस्थितानि सर्वं तद् अन्येतेभ्यः अतिबहुत्वात् खलु केचिद् अपरिसङ्ख्यायन्न आचक्षते श्रोतांसि परिसङ्ख्येयानि पुनरन्ये तेषां तु खलु स्रोतसां यथा स्थूलं कतिचित् प्रकारान् मूलतश्च प्रकोपविज्ञानतश्च अनुव्याख्यास्यामः ये भविष्यन्ति अलनम् अनुक्तार्थज्ञानाय ज्ञानवतां विज्ञानाय च अज्ञानवताम् तद्यथा प्राण उदक अन्न रस रुधिर मांस मेदो अस्थि मज्जा शुक्र मूत्र पुरुष स्वेदवाहिनी इति वातपित्तश्लेष्माणां पुनः सर्वशरीरचराणां सर्वाणि स्रोतांसि अयनभूतानि तद्वत् इन्द्रियाणां पुनः सत्त्वादीनां केवलं चेतनावत् शरीरम् अयनभूतम् अधिष्ठानभूतं च तद् एतत् स्रोतसां प्रकृतिभूतत्वात् न विकारैः उपसृज्यते शरीरं तत्र प्राणवाहानां स्रोतसां हृदयं मूलं महास्रोतश्च प्रदुष्टानां तु खलु येषाम् इदं विशेषविज्ञानं भवति तद्यथा अतिसृष्टम् अतिबद्धं कुपितम् अल्पाल्पमभीक्षणं वा सशब्दशूलम् उच्छ्वसन्तं दृष्ट्वा प्राणवाहानि अस्य स्रोतांसि प्रदुष्टानीति विद्यात् उदकवाहानां स्रोतसां तालु मूलं क्लोम च प्रदुष्टानां तु खलु येषामिदं विशेषविज्ञानं भवति तद्यथा जिह्वा तालु कंठत क्लोम शोषम पिपासां च अतिप्रवृद्धां दृष्टा उदकवाहनस्य स्रोतांसि प्रदुष्टानीति विद्यात् अन्नवाहनां स्रोतसाम् आमाशयो मूलं वामं च पार्श्वं प्रदुष्टानां तु खलु येषामिदं विशेषविज्ञानं भवति तद्यथा अनन्न अभिलाषणम् अरोचक अविपाकौ छरदिं च दृष्ट्वा अन्नवाहनस्य स्रोतांसि प्रदुष्टानीति विद्यात् रसवाहनां स्रोतसां हृदयं मूलं दश च धमन्याः शोणितवाहनां स्रोतसां यकृतमूलं प्लीहा च मांसवाहनां च स्रोतसां स्नायुमूलं त्वक् च मेदोवाहनां स्रोतसां वृक्कौ मूलं वपावहनं च अस्थिवाहनां स्रोतसां मेदोमूलं जघनं च मज्जवाहनां स्रोतसां अस्थिनीमूलं सन्धयश्च शुक्रवाहनां स्रोतसां वृषणौ मूलं शेफश्च प्रदुष्टानां तु खलु येषां रसादिवः स्रोतसां विज्ञानानि उक्तानि विविधाशितपीतीये यानि एव हि धातूनां प्रदोषविज्ञानानि तानि एव यथा स्वं प्रदुष्टानां धातुस्रोतसां मूत्रवाहनां स्रोतसां बस्तिर्मूलं वंक्षणौ च प्रदुष्टानां तु खलु येषामिदं विशेषविज्ञानं भवति तद्यथा अतिसुष्टम् अतिबद्धं प्रकुपितम् अल्पाल्पम् अभीक्षणं वा बहलं सशूलं मूत्रयन्तं दृष्ट्वा मूत्रवाहिनी अस्य स्रोतांसि प्रदुष्टानीति विद्यात् पुरुषवाहानां स्रोतसां पक्वाशयो मूलं स्थूलगुदञ्च प्रदुष्टानां तु खलु येषाम् इदं विशेषविज्ञानं भवति तद्यथा कृच्छ्रेण अल्पाल्पं सशब्दशूलम् अतिद्रवम् अतिग्रथितम् अतिबहु च उपविशन्तं दृष्ट्वा पुरुषवाहिन्यस्य स्रोतांसि प्रदुष्टानीति विद्यात् स्वेदवाहानां स्रोतसां मेदोमूलं लोमकूपाश्च प्रदुष्टानां तु खलु येषाम् इदं विशेषविज्ञानं भवति तद्यथा अस्वेदनम् अतिस्वेदनं पारुष्यम् अतिश्लक्ष्णताम् अङ्गस्य परिदाहं लोमहर्षं च दृष्ट्वा स्वेदवाहनस्य स्रोतांसि प्रदुष्टानीति विद्यात् स्रोतांसि शिराः धमन्याः रसायन्याः रसवाहिन्याः नाड्याः पन्थानः मार्गाः शरीरछिद्राणि संवृतानि स्थानानि आशयाः निकेताश्च इति शरीरधात्वावकाशानां लक्षालक्षाणां नामानि भवन्ति तेषां प्रकोपात् स्थानस्थाश्च एव मार्गाश्च शरीरधातवः प्रकोपम् आपद्यन्ते इतरेषां प्रकोपादितराणि च स्रोतांसि एव धातवश्च धातूनेव प्रदूषयन्ति प्रदुष्टाः तेषां सर्वेषाम् एव वातपित्तश्लेष्मणाः प्रदुष्टाः दूषयितारो भवन्ति दोषस्वभावात् इति भवन्ति चात्र क्षयात् सन्धारणाद्रोक्षात् व्यायामात् क्षुधितस्य च प्राणवाहिनी दुष्यन्ति स्रोतांसि अन्यैश्च दारुणैः औष्ण्यादामाद्भयात् पानात् अतिशुष्कान्न सेवनात् अम्बुवाहिनी दुष्यन्ति तृष्णायाश्च अतिपीडनात् अतिमात्रस्य च अकाले च अहितस्य च भोजनात् अन्नवाहिनी दुष्यन्ति वैगुण्यात् पावकस्य च गुरुशीतम् अतिस्निग्धम् अतिमात्रं समश्नतां रसवाहिनी दुष्यन्ति चिन्त्याणां च अतिचिन्तनात् विदाहिनी अन्नपानानि स्निग्धोष्णानि द्रवाणि च रक्तवाहिनी दुष्यन्ति भजतां च आतप आनलौ अविशन्दिनी भोज्यानि स्थूलानि च गुरुणि च मांसवाहिनी दुष्यन्ति भुक्त्वा च स्वपतां दिवा अव्यायामाद्दिवा स्वप्नात् मेद्यानां च अतिभक्षणात् मेदोवाहिनी दुष्यन्ति वारुण्याश्च अतिसेवनात् व्यायामादतिसंक्षोभात् अस्नाम् अतिविघट्टनात् अस्थिवाहिनी दुष्यन्ति वातलानां च सेवनात् उत्पेशात् अभिषन्दात् अभिघातात् प्रपीडनात् मज्जवाहिनी दुष्यन्ति विरुद्धान्नां च सेवनात् अकालयोनिगमनात् निग्रहात् अतिमैथुनात् शुक्रवाहिनी दुष्यन्ति शस्त्रक्षाराग्निभिस्तथा मूत्रित उदकभक्ष्यस्त्रीसेवनात् मूत्रनिग्रहात् मूत्रवाहिनी दुष्यन्ति क्षीणस्य अविक्षतस्य च सन्धनात् अत्याशनात् अजीर्णात् अध्यशनात् तथा वर्चुवाहिनी दुष्यन्ति दुर्बल अग्नेः कृशस्य च
व्यायामाद् अतिसन्तापात् शीत उष्ण क्रमसेवनात् स्वेदवाहिनी दुष्यन्ति क्रोधशोकभयैस्तथा आहारश्च विहारश्च यः स्यात् दोषगुणैः समः धातुभिर्विर्गुणश्चापि स्रोतसां सप्रदूषकाः अतिप्रवृत्तिसङ्गो वा शिराणां ग्रन्थ्योऽपि वा विमार्गगमनं चापि स्रोतसां दुष्टिलक्षणं स्वधातुसमवर्णानि वृत्तस्थूलानि अनूनि च स्रोतांसि दीर्घान्यकृतया प्रतानसदृशानि च प्राण उदकन्नवहानां दुष्टानां श्वासिकी क्रिया कार्या तृष्णोपशमनि तथैव आमकदौशिके विविधा शीतपितीये रसादीनां यदौषधं रसादिस्रोतसां कुर्यात् यथा स्वम् उपक्रमम् मूत्रविट्स्वेदवाहानां चिकित्सा मूत्रकृच्छ्रिकी तथा अतिसारिकी कार्या तथा ज्वरचिकित्सिकी तत्र श्लोकः त्रयोदशानां मूलानि स्रोतसां दुष्टिलक्षणं सामान्यं नाम पर्यायाः कोपनानि परस्परं दोषहेतुपृथक्त्वेन भेषजुद्देश एव च स्रोतो विमाने निर्दिष्टस्तथा च आदौ विनिश्चयाः केवलं विदितं यस्य शरीरं सर्वभावतः शारीरा सर्वरोगाश्च स कर्मसु न मुह्यति इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने स्रोतविमानं नाम पञ्चमोऽध्यायः षष्ठोऽध्यायः अथातो रोगाणिकं विमानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः द्वे रोगाणिके भवतः प्रभावभेदेन साध्यम् असाध्यञ्च द्वे रोगाणिके बलभेदेन मृदुदारुणञ्च द्वे रोगाणिके अधिष्ठानभेदेन मनोअधिष्ठानं शरीराधिष्ठानञ्च द्वे रोगाणिके निमित्तभेदेन स्वधातुवैषम्यनिमित्तम् आगन्तुनिमित्तञ्च द्वे रोगाणिके आशयभेदेन आमाशयसमुत्थं पक्वाशयसमुत्थञ्च इति एवम् एतत् प्रभाव बल अधिष्ठान निमित्त आशय भेदाद्वैध्यम सद्भेद प्रकृत्यंतरेण भिद्यमानम अथवापि संध्यमानम स्याद् एकत्वं बहुत्वं वा एकत्वं तवद एकम एव रोगाणिकं दुःख सामान्यात् बहुत्वं तु दश रोगाणिकानि प्रभाव भेदादीना भवन्ति बहुत्वमपि संख्येयं स्याद् असंख्येयं वा तत्र संख्येयं तावद् यथोक्तम् अष्टोदर्ये अपरिसंख्येयं पुनर्यथा महारोगाध्याये ऋक्वर्णसमुत्थानादीनाम् असंख्येयत्वात् न च संख्याग्रेषु भेद प्रकृति अंतर्येषु विगितिरि इति अतो दोषवती स्यात् अत्र काचित् प्रतिज्ञा न च अविगितिरि इति अतः स्यात् दोषवती भेत्ता हि भेद्यम् अन्यथा भिन्नति अन्यथा पुरस्ताद् भिन्नं भेद प्रकृति अंतरेण भिन्दन् भेद संख्या विशेषम् आपादयत्येणिकधा न च पूर्वं भेदाक्रम उपहन्नति समानायामपि खलु भेद प्रकृति प्रकृतानाम् उपरूप प्रकृता अनुप्रयोगा अंतरम अपेक्षं सन्ति हि अर्थान्तराणि समान शब्दाभिः हतानि सन्ति च अनर्थान्तराणि पर्याय शब्दाभिः हितानि समानो हि रोग शब्दो दोषेषु च व्याधिषु च दोषा हि अपि रोग शब्दम आतंक शब्दम यक्ष्म शब्दम दोष प्रकृति शब्दम विकार शब्दं च लभते व्याधयश्च रोग शब्दमात् आतंक शब्दं यक्ष्म शब्दं दोष प्रकृति शब्दं विकार शब्दं च लभन्ते तत्र दोषेषु च एव व्याधिषु च रोग शब्दाः समानाः शेषेषु तु विशेषवान् तत्र व्याधयो अपरिसंख्यया भवन्ति अतिबहुत्वात् दोषास्तु खलु परिसंख्यया भवन्ति अनतिबहुत्वात् तस्मात् यथा चित्रं विकारान् उदाहरणार्थम् अनवशेषेण च दोषान् व्याख्यास्यामः रजस्तमश्च मानसो दोषौ तयोर्विकारः काम क्रोध लोभ मोह ईर्ष्या मान मद शोक चिन्तोद्वेग भय हर्षादयः मात्तपित्त श्लेष्मानस्तु खलु शारीरः दोषाः तेषामपि च विकारा ज्वर अतिसार शोफ शोष श्वासमेह कुष्ठादयः इति दोषाः केवल व्याख्याता विकारैरेकदेशश्च तत्र खलु येषां द्वयानामपि दोषाणां त्रिविधं प्रकोपनं तद्यथा असात्मेन्द्रियार्थसंयोगाः प्रज्ञा अपराधः परिणामश्च इति प्रकुपितास्तु खलु ते प्रकोपन विशेषात् दुष्य विशेषाश्च विकार विशेषान् अभिनिर्वर्तयन्ति अपरिसंख्येयान् ते च विकाराः परस्परम् अनुवर्तमानाः कदाचित् अनुपद्नान्ति कामादयो ज्वरादयश्च नियतस्तु अनुबन्धो रजस्तमसो परस्परं न ह्यरजस्कं तमः प्रवर्तते शारीरदोषाणाम् एकधिष्ठानीयानां सन्निपातः संसर्गो वा समानगुणत्वात् दोषा हि दूषणैः समानाः तत्र अनुबन्ध अनुबन्धकृतो विशेषः स्वतन्त्रो व्यक्तिलिङ्गो यथोक्त समुत्थान प्रशमो भवत्यनुबन्ध्याः तद्विपरीतलक्षणस्तु अनुबन्धः अनुबन्धलक्षण समन्वितास्तत्र यदि दोषा भवन्ति तत्त्रिकं सन्निपातम् आचक्षते द्वयं वा संसर्गम् अनुबन्ध अनुबन्ध विशेषकृतस्तु बहुविधो दोषभेदाः एवं एष संज्ञा प्रकृतो विषजां दोषेषु व्याधिषु च नाना प्रकृति विशेषव्यूहुः अग्निषु तु शारीरेषु चतुर्विधो विशेष बलभेदेन भवति तद्यथा तीक्ष्णो मंदः समो विषमश्चैति तत्र
तीक्ष्णो अग्निः सर्व अपचार असहाः तद् विपरीतलक्षणस्तु मन्दाः समस्तु खलु अपचारतः अपचारतो विकृतिम् आपद्यते अनपचारातस्तु प्रकृतावतिष्ठते समलक्षण विपरीतलक्षणस्तस्तु विषम इति एते चतुर्विधा भवन्ति अग्निश्चतुर्विधानाम् एव पुरुषाणां तत्र समवातपित्तश्लेष्माणां प्रकृतिस्थानां समा भवन्त्यग्नयः वातलानां तु वात अभिभूते अग्न्यधिष्ठाने विषमा भवन्त्यग्नयः पित्तलानां तु पित्ताभिभूते हि अग्नि अधिष्ठाने तीक्ष्णा भवन्ति अग्नयः श्लेष्मलानां तु श्लेष्माभिभूते अग्नि अधिष्ठाने मंदा भवन्ति अग्नयः तत्र केचिदाहुः न समवातपित्तश्लेष्माणो जन्तवः सन्ति विषम आहार उपयोगित्वात् मनुष्याणां तस्माच्च वातप्रकृतयः केचित् पित्तप्रकृतयः केचित् पुनः श्लेष्मप्रकृतयो भवन्ति इति तच्च अनुपपन्नं कस्मात् कारणात् समवातपित्तश्लेष्माणं हि रोगम् इच्छन्ति भिषजाः यतः प्रकृतिश्च आरोग्यार्थ च भेषज प्रवृत्तिः सा चेष्टा रूपा तस्मात् सन्ति समवातपित्तश्लेष्माणाः न खलु सन्ति वातप्रकृतयः पित्तप्रकृतयः श्लेष्मप्रकृतयो वा तस्य किल दोषस्य आधिक्यात् सा दोषप्रकृतिरुच्यते मनुष्याणां न च विकृतेषु दोषेषु प्रकृतिस्थं उपपद्यते तस्मात् न एताः प्रकृतयः सन्ति तु खलु वातलः पित्तलः श्लेष्मलाश्च अप्रकृतिस्थास्तु ते ज्ञेयाः तेषां तु खलु चतुर्विधानां पुरुषाणां चत्वार्य अणुप्रणिधानानि श्रेयस्कराणि भवन्ति तत्र समसर्वधातूनां सर्वाकारसमम् अधिकदोषाणां तु त्रयाणां यथासमं दोषाधिक्यम् अभिसमीक्ष्य दोषप्रतिकूलयोगिनी त्रीणि प्रणिधानानि श्रेयस्कराणि भवन्ति यावद् अग्नेः समीभावात् समे तु समम् एव कार्यम् एवं चेष्टा भेषजप्रयोगाश्च परे तान् विस्तारेण अनुव्याख्यास्यामः त्रयस्तु पुरुषा भवन्ति आतुराः ते तु अनआतुरास्तन्त्रा अन्तर्याणां भिषजां तद्यथा वातलः पित्तलः श्लेष्मलश्च इति तेषाम् इदं विशेषविज्ञानं वातलस्य वातनिमित्तः पित्तलस्य पित्तनिमित्तः श्लेष्मलस्य श्लेष्मनिमित्ता व्याधयः प्रायेण बलवन्तश्च भवन्ति तत्र वातलस्य वातप्रकोपणानि सेवमानस्य क्षिप्रं वातः प्रकोपम् आपद्यते न तथेतरौ दोषौ स तस्य प्रकोपम् आपन्नो यथोक्तैः विकारैः शरीरम् उपतपति बलवर्णसुखायुषाम् उपघाताय तस्य अवजयनं स्नेहस्वेदो विधियुक्तो मृदूनि च संशोधनानि स्नेह उष्ण मधुर अम्ललवणयुक्तानि तद्वदभ्यवहार्याणि अभ्यङ्ग उपनाहन उद्वेष्टन उन्मर्दन परिषेक अवगाह संवाहन पीडन वित्रासन विस्मापन विस्मारणानि सुरासवविधानं स्नेहाश्च अनेक योनयो दीपनीय पाचनीय वातः विरेचनीय उपहितास्तथा शतपाकाः सहस्रपाकाः सर्वशस्त्र प्रयोगार्थः बस्तयः बस्तिनियमः सुखशीलता च इति पित्तलस्यापि पित्तप्रकोपानि सेवमानस्य क्षिप्रं पित्तं प्रकोपम् आपद्यते न तथेतरौ दोषौ तदस्य प्रकोपम् आपन्नं यथोक्तैः विकारैः शरीरम् उपतपति बलवर्णसुखायुषाम् उपघाताय तस्य अवजयनं सर्पिष्पाणं सर्पिषा च स्नेहनम् अधश्च दोषहरणं मधुरतिक्तकषाय शीतानां च औषध अव्यवहार्याणाम् उपयोगः मृदु मधुर सुरभि शीतरुद्राणां गन्धानां च उपसेवा मुक्तामणिहार वलिनां च परमशिशिर वारि संस्थितानां धारणम् उरसा क्षणे क्षणे अग्रचन्दन प्रियंगुका लिय मृणाल शीतवात वारी भीर उत्पल कुमुद कोकणद सौगंधिक पद्मानुगतैश्च वारिभिरभिप्रोक्षणं श्रुति सुख मृदु मधुर मनोअनुगुणानां च गीतवादित्राणां श्रवणं च अभ्युदयानां सुहृद्भिः संयोगश्चेष्टाभिः स्त्रीभिः शीतोपहित अंशुकस्त्रधारिणीभिः निशाकरांशु शीतल प्रवात हर्म्यवासाः शैलांतर पुलिन शिशिर सदन वसन व्यंजन पवन सेवनम रम्याणां च उपवनानां सुख शिशिर सुरभि मारुत उपहितानाम् उपसेवनं सेवनञ्च पद्म उत्पल नलीन कुमुद सौगंधिक पुंडरीक शतपत्रहस्तानां सौम्यानां च सर्वभावानाम् इति श्लेष्मलस्यापि श्लेष्मप्रकोपणानि सेवमानस्य क्षिप्रं श्लेष्मा प्रकोपम् आपद्यते न तथेतरौ दोषौ स तस्य प्रकोपम् आपन्नो यथोक्तविकारैः शरीरम् उपतपति बलवर्णसुखायुषाम् उपघाताय तस्य अवजयनं विधियुक्तानि तीक्ष्ण उष्णानि संशोधनानि रुक्षप्रायाणि चाभ्यवहार्याणि कटुतिक्तकषाय उपहितानि तथैव धावन लंघन प्लवन परिसरण जागरण नियुद्ध व्यवाय व्यायाम उन्मर्दन स्नान उत्सादनानि विशेषस्तीक्ष्णानां दीर्घकालस्थितानां च मद्यानाम् उपयोगः सधूमपानाः सर्वशस्त्रोपवासाः तथोष्णं वासाः सुखप्रतिषेधश्च सुखार्थम् एव इति भवति चात्र सर्वरोग विशेषज्ञ सर्वकार्य विशेषविद सर्वभेषज तत्वज्ञो राज्ञा
प्राणपतिर्भवेदिति। तत्र श्लोकः प्रकृत्यन्तर्भेदेन रोगानिकविकल्पनं परस्परविरोधश्च सामान्यं रोगदोषयोः दोषसङ्ख्याविकाराणाम् एकदेशाप्रकोपनं चरणं प्रति चिन्ता च कायाग्नेर्दुक्षणानि च नराणां वातलादीनां प्रकृतिस्थापनानि च रोगानि के विमाने अस्मिन् व्यावृत्तानि महर्षिणा इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने रोगानिकविमानं नाम षष्ठोऽध्यायः। सप्तमोऽध्यायः अथातो व्याधितरूपीयं विमानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। सप्तमोऽध्यायः अथातो व्याधितरूपीयं विमानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। ये खलु द्वौ पुरुषौ व्याधितरूपौ भवतः गुरुव्याधितः लघुव्याधितश्च। तत्र गुरुव्याधित एकः सत्त्वबलशरीरसम्पद उपेतत्वात् लघुव्याधित इव दृश्यते। लघुव्याधितोऽपरः सत्त्वादीनाम् अधमत्वात् गुरुव्याधित एव दृश्यते। तयोरौ कुशलः केवलं चक्षुषेव रूपं दृष्ट्वा अध्यवस्यन्तो व्याधिगुरुलाघवे विप्रतिपद्यन्ते। न हि ज्ञान अवयवेन कृत्स्नेनेये विज्ञानम् उत्पद्यते। विपरीतपन्नास्तु खलु रोगज्ञाने उपक्रमणीययुक्तज्ञाने चापि विप्रतिपद्यन्ते। ते यदा गुरुव्याधितं व्याधितरम् उपासादयन्ति तदा तम् अल्पदोषं मत्वा संशोधनकाले अस्मै मृदुसंशोधनं प्रयच्छन्तो भूय एवस्य दोषान् उदीरयन्ति। यदा तु लघुव्याधितं गुरुव्याधितरूपम् आसादयन्ति तदा तं महादोषं मत्वा संशोधनकाले अस्मै तीक्ष्णं संशोधनं प्रयच्छन्तो दोषान् अतिनिवृत्य शरीरमस्य क्षिण्वन्ति। एवम् अवयवेन ज्ञानस्य कृत्स्नेनेये ज्ञानम् अभिमन्यमानाः परिस्खलन्ति। विदित एव वेदितव्यास्तु भेषजाः सर्वं सर्वथा यथासम्भवं परीक्षाध्यवस्यन्तो न क्वचिदपि विप्रतिपद्यन्ते यथेष्टम् अर्थम् अभिनिर्वर्तयन्ति च इति भवन्ति च अत्र। सत्त्वादीनां विकल्पेन व्याधिरूपम् अथातुरे दृष्ट्वा विप्रतिपद्यन्ते बाला व्याधि बलाबले। ते भेषजमयोगेन कुर्वन्त्यज्ञानमोहिताः व्याधितानां विनाशाय क्लेशाय महति अपि वा प्राज्ञास्तु सर्वमाज्ञाय परीक्षम् इह सर्वथा न सस्खलन्ति प्रयोगेषु भेषजानां कदाचन इति। व्याधितरूपाधिकारे व्याधितरूपसङ्ख्याग्रसम्भवं व्याधितरूपहेतु विप्रतिपत्तौ कारणं स अपवादं सम्प्रतिपत्तिकारणं च अनपवादं निशम्य भगवन्तम् आत्रेयम् अग्निवेशोऽतः परं सर्वक्रिमीणां पुरुषसंश्रयाणां समुत्थानस्थान वर्णनाम प्रभाव चिकित्सितविशेषान् परपक्षोपरशृङ्गृह्य पादौ। अथास्मै प्रोवाच भगवान् आत्रेयः इह खलु अग्निवेश 20 क्रिमयः पूर्वम् उद्दिष्टा नानाविधेन प्रविभागेन अन्यत्र सहजेभ्यः ते पुनः प्रकृतिभिर्विभज्यमानाश्चतुर्विधा भवन्ति। तद्यथा पुरुषजाः श्लेष्मजाः शोणितजा मलजाश्च इति। तत्र मलो बाह्याभ्यन्तरश्च। तत्र मलजातान् मलजान् संचक्ष्महे तेषां समुत्थानं मृजावर्जनं स्थानं केशश्मश्रुलोमपक्ष्मावसांसि संस्थानम् अणुस्तिलाकृतयो बहुपादाश्च वर्णः कृष्णः शुक्लश्च नामानि यूकाः पिपीलिकाश्च प्रभावः कण्डुजननं कोठपीडकाभिनिर्वर्तनं च चिकित्सितं तु खलु येषाम् अपकर्षणं मलोपघाताः मलकराणां च भावानाम् अनुपसेवनम् इति। शोणितजानां तु खलु कुष्ठैः समानं समुत्थानं स्थानं रक्तवाहिन्यो धमन्याः संस्थानम् अणवो वृत्ताश्चापादश्च सूक्ष्मत्वाच्चैकै भवन्त्यदृश्यः वर्णाः ताम्राः नामानि केशादा लोमादा लोमद्वीपाः सौरसा औडुम्बरा जन्तुमातरश्च इति। प्रभावः केशश्मश्रु नखलोम पक्षामपध्वंसः व्रणगतानां च हर्षकण्डुतोदसंस्फलनानि अतिवृद्धानां च त्वक्शिरास्नायु मांसतरुणास्थिभक्षणमिति। चिकित्सितमपि येषां कुष्ठैः समानं तद् उत्तरकालम् उपदेक्ष्यामः। श्लेष्मजाः क्षीरगुडतिल मत्स्य अनुपमांसपिष्टान्न परम अन्न कुसुम्ब स्नेहाजीर्ण पुतिक्लिन्न संकीर्ण विरुद्ध असात्म्य भोजन समुत्थानाः तेषाम् आमाशयस्थानं ते प्रवर्धमानात् ऊर्ध्वम् अधो वा विसर्पयन्ति उभयतो वा। संस्थान वर्ण विशेषास्तु श्वेताः पृथुबद्न संस्थानाः केचित् वृत्तपरिणाः गण्डुपदाकृतयः श्वेता ताम्रावभासाश्च केचिद् अणवो दीर्घास्तन्तु आकृतयः श्वेताः तेषां त्रिविधानां श्लेष्मनिमित्तानां कृमीणां नामानि अन्त्रादाः उदरादाः हृदयचराः चूरचः
चूरवाः दर्भपुष्पाः सौगन्धिकाः महागुदश्च इति प्रभावोल्लासः अस्य संश्रमणम् अरोचक अविपाकौ ज्वर मूर्छा जृम्भा क्षवथु अनाह अंगमर्दः छर्दी कार्श्यं पारुष्यञ्च इति पुरुषास्तुल्य समुत्थानः श्लेष्मजहि तेषां स्थानं पक्वाशयाः ते प्रवर्तमानस्तु अधः विसर्पन्ति यस्य पुनरामाशयम् अभिमुखाः स्युर् अनन्तरं तदनन्तरं तस्यो उद्गारनिश्वासः पुरुषगन्धिनः स्युः संस्थान वर्णविशेषास्तु सूक्ष्मवृत्तपरिणाहाः श्वेता दीर्घा ऊर्णांशु सौकाशाः केचित् पुनः स्थूलवृत्तपरिणाहाः श्याव अनिल हरितपीताः तेषां नामानि ककेरुकाः मकेरुकाः लेलीयः सशूलकाः सौसुरादाश्च इति प्रभावः पुरुषभेदः कार्श्यं पारुष्यं लोमहर्षाभिर्निवर्तनं च त एव च अस्य गुदमुखं परितुदन्तः कण्डुं च उपजन्यन्तो गुदमुखं पर्यासते त एव जातहर्षो गुदनिष्क्रमणम् अतिवेलं कुर्वन्ति इति एष श्लेष्मजानां पुरुषाणां च कृमीणां समुत्थानादिविशेषः चिकित्सितं तु खलु येषां समासेन उपदिश्य पश्चात् विस्तरेण उपदेक्षामः तत्र सर्वकृमीणाम् अपकर्षणम् एव आदितः कार्यं ततः प्रकृतिविघातः अनन्तरं निदानोक्तानां भावानाम् अनुसेवनम् इति तत्र अपकर्षणं हस्तेन अभिगृह्य विमृश्य उपकरणवन्ता अपनयनम् उपकरणेन वा स्थानगतानां तु कृमीणां भेषजेन अपकर्षणं न्यायतः तच्चतुर्विधं तद्यथा शिरोविरेचनं वमनं विरेचनम् अस्थापनं च इति अपकर्षणविधिः प्रकृतिविघातस्तु येषां कटुतिक्तकषायक्षार उष्णानां द्रव्याणाम् उपयोगः यच्चान्यदपि किञ्चित् श्लेष्मपुरुषप्रत्यनिकभूतं तत् स्यात् इति प्रकृतिविघातः अनन्तरं निदानोक्तानां भावानाम् उपसेवनं यदुक्तं निदानविधौ तस्य विवर्जनं तथा प्रायाणां च अपरेषां द्रव्याणाम् इति लक्षणतश्चिकित्सितम् अनुव्याख्यातं तद् एतदेव पुनर्विस्तरेणपि उपदेक्ष्यते अथ एनं कृमिकोष्ठम् आतुरम् अग्रे षड्रात्रं सप्तरात्रं वा स्नेहस्वेदाभ्याम् उपपाद्य स्वभूते एनं संशोधनं पायिता अस्मिति क्षीरगुडदधि तिल मत्स्य अनुप मांस पिष्टान्न परमान्न कुसुम स्नेह संप्रयुक्तभोज्यैः सायं प्रातश्च उपपादयेत् समुदीरणार्थं कृमीणां कोष्ठाभिसरणार्थं च भिषक् अथ व्युष्टायां रात्र्यां सुखोषितं सुप्रजीर्णभक्तं च विज्ञायास्थापनवमन विरेचनैः तदहरेव उपपादयेत् उपपादनीयश्चेत् स्यात् सर्वान् परीक्ष विशेषान् परीक्ष सम्यक् अथ आहारेति ब्रूयात् मूलक सर्षप लशुन करंज शीघ्रु मधुशीघ्रु खरपुष्पा भूस्तृण सुमुख सुरस कुठेरक गंडीर कालमालक पर्णासक शवक फणिज्जकानि सर्वाणि अथवा यथालाभं तान्यारुतान्य अभिसमीक्ष खण्डश्च छेदयित्वा प्रक्षाल्य पानीयेन सुप्रक्षालितायां स्थाल्यां समावाप्य गोमूत्रेण अर्धोदकेन अभिषिच्य साधयेत् सततम् अवघट्टयन् दर्व्या तमुपयुक्तं भूयिष्ठे अम्भसि गतरसैषु औषधेषु स्थालिम् अवतीर्य सुपरिपूतं कषायं सुखोष्णं मदनफलपिप्पली बिडङ्गकल्कतैः लोपहितं स्वर्जिका लवणितम् अभ्यासिच्य वस्तौ विधिवद आस्थापयेदेनं तथा अर्कालर्क कुटज अढकी कुष्ठक एडर्य कषायेन वा तथा शीघ्रुपिलु कुस्तुम्बुरु कटु का सर्षप कषायेन तथा अमलक शृंगवेर दारुहरिद्रा पीचुमर्द कषायेन मदन फलादि संयोग संपादितेन त्रिवारं सप्तरात्रं वा स्थापयेत् प्रत्यागते च पश्चिमे वस्तौ प्रत्याश्वस्तं तद् हरे वो भयतो भागहरं संशोधनं पायेद् युक्तया तस्य विधिरुपदेक्ष्यन्ते मदनफलपिप्पली कषायस्य अर्धाञ्जलिमात्रेण त्रिवृत्कल्क अक्षमात्रम् आलोड्य पातुम् अस्म प्रयच्छेत तदस्य दोषम् उभयतो निर्हरति साधु एवम् एव कल्पोक्तानि वमनविरेचनानि प्रतिसंसृज्य पायेद् एनं बुद्ध्या सर्वविशेषाणां वेक्षमाणो भिषक् अथ एनं सम्यक् विरिक्तं विज्ञाय अपराह्णे शैखरिककषायेन सुखोष्णेन परिसेचयेत् तेन एव च कषायेन बाह्याभ्यन्तरान् सर्वोर्धकार्थान् कारयेच्छ्वश्वत् तद्भावे कटुतिक्तकषायाणाम् औषधानां क्वाथमूत्रक्षारेर्वा परिसेचयेत् परिसिक्तं चयनं निवातम् आगारम् अनुप्रवेश्य पिप्पलिमूल चव्यक्चित्रकशृङ्गवेर सिद्धेन यवाग्वादिना क्रमेण उपचरेत् विलेपिक्रमागतं च एनम् अनुवासयेत् विडङ्गतैलेकान्तरं द्विस्त्रिर्वा यदि पुनरस्य अतिप्रवृद्धात् शीर्षादान् किमिन्
मन्ये शिरस्य एव अभिसर्पतः कदाचित् ततः स्नेहस्वेदाभ्यामस्य शिर उपपाद्य विरेचयेत् अपामार्गतण्डुलादिना शिरोविरेचनेन। यस्तु अव्यवहार्यविधिः प्रकृतिविधायोक्तः कृमीणाम् अथ तम् अनुव्याख्यास्यामः। मूलकपर्णि समूलाग्रप्रतानमावृत्य खण्डश्छेदयित्वा ओलूदखले शोधयित्वा पाणिभ्यां पीडयित्वा रसं गृह्णात्। तेन रसेन लोहितशालितण्डुलपिष्टं समालोड्य पूपलिकां कृत्वा विधुमेषु अङ्गारेषु कुड्य विडङ्गतैल लवणोपहितां कृमिकोष्ठाय भक्षयितुं प्रयच्छेत्। अनन्तरं च अम्लकाञ्जिकामुच्छ्विदा पिप्पल्यादि पञ्चवर्ग संसृष्टं सलवणम् अनुपायेत्। अनेन कल्पेन मार्कव अर्कसहचर नीपनिर्गुण्डी सुमुख सुरस कुठेरक गण्डीर कालमालक पर्णास क्षवक फणिज्जक बकुल कुटज सुवर्णक्षीरीश्वरसाणाम् अन्यतम अस्मिन् कारयेत्। पुपलिकाः तथा किणिः किराततिक्तक कसुवः मलकहरिति की बिभीतकी स्वरसेषु कारयेत्। पुपुलिकाः स्वरश्चांस्तेषाम् एकेकशो द्वन्द्वशः सर्वशो वा मधुविलितान् प्रातरनन्नाय प्रातुं पायच्छेत्। अथाश्वशकृदाऋत्य महति किलिञ्जके परस्तिर्यातपे शोषयित्वा ऊदुखले शोधयित्वा दृषदि पुनः सूक्ष्मचूर्णानि कारयित्वा बिडङ्गकषायेन त्रिफलाकषायेन वा अष्टकृत्वो दशकृत्वो वा तपे सुपरिभावितानि भावयित्वा दृष्टादि पुनः सूक्ष्माणि चूर्णानि कारयित्वा नवे कलशे समावाप्यानुगुप्तं निधापयेत्। तेषां तु खलु चूर्णानां पाणितलं यावद्वा साधु मन्येत् तत् क्षोद्रेण संसृज्य कृमिकोष्ठिने लेढुं प्रयच्छेत्। तथा भल्लातकास्तीन्यारुद कलशप्रमाणेन चापोथ्य स्नेहभाविते दृढे कलशे सूक्ष्माणेक छिद्रबध्ने शरीरम् उपवेष्ट्य मृदावलिप्ते समावायोप्येन पिधाय भूमावकण्ठं निखातस्य स्नेहभावितस्य एव अन्यस्य दृढस्य कुम्भस्य उपरि समारोप्य समन्ताद् गोमयेरुपचित्य दाहयेत्। स यदा जानीयात् साधुदग्धानि गोमयानि विगतस्नेहानि च भल्लातक अस्तिनि इति ततस्तुं कुसुम्भम् उद्धरेत्। अथ तस्मात् द्वितीयात् कुम्भात् स्नेहम् आदाय बिडङ्गतण्डुलचूर्णैः स्नेहार्धमात्रैः प्रतिसंसृज्यातपे सर्वमहा स्थापयित्वा ततोऽस्मै मात्रां प्रयच्छेत् प्राणायाः। तेन साधु विरिच्यते विरिक्तस्य चाणुपूर्वी यथोक्ता। एवमेव भद्रदारु सरलकाष्ठस्नेह अनुपकल्प्य प्रातुं प्रयच्छेत्। अनुवासयेच्च एनम् अनुवासनकाले। अथाहारेति ब्रूयात्। शारदान्नवनस्तिलान् सम्पुदुपेतान् तान् आरुत्य सुनिष्पुतान् निष्पूय सुशुद्धान् शोधयित्वा विडङ्गकषाये सुकोशने प्रक्षिप्य निर्वापयेदा आदोषगमनात्। गतदोषान् अभिसमीक्ष्य सुप्रलूनान् प्रलुञ्ज्य पुनरेव सुनिष्पुतान् निष्पूय सुशुद्धान् शोधयित्वा विडङ्गकषायेन त्रिसप्तकृत्वा सुपरिभावितान् भावयित्वा आतपे शोषयित्वा उलूखले संक्षुद्य ऋष्यधि पुनः श्लक्ष्णपिष्टान् कारयित्वा द्रोण्याम् अभ्यवदाय विडङ्गकषायेन मुहुर्मुहुर्वसिञ्चन् पाणिर्मर्दमेव मर्दयेत्। तस्मिन्नस्तु खलु परपीड्यमाने यत् तैलम् उदीयात् तत् पाणिभ्यां पर्यादाय शुचौ दृढे कलशे नस्यानुगुप्तं निधापयेत्। अथाहारेति ब्रूयात्। तिल्वकोद्दालकयोद्वौ बिल्वमात्रौ पिण्डौ श्लक्ष्णपिष्टौ विडङ्गकषायेन तद् अर्धमात्रौ श्यामा त्रिवृत्ताया अतो अर्धमात्रौ दन्ती द्रवन्त्योः अतो अर्धमात्रौ च चव्यचित्रकयोर् इति। एतं सम्भारं विडङ्गकषायस्य अर्ध अडकमात्रेण प्रतिसंसृज्य तत्तैलप्रशस्तं समावाप्य सर्वम् आलोड्य महति पर्योगे समासिच्चागणाव अधिश्रित्यासने सुखोपविष्टः सर्वतः स्नेहम् अवलोकयन्नजस्रं मृद्वग्निना साधयेद्वयर्वा सततम् अवघट्टयन्। स यदा जानीयाद्विरमति शब्दाः प्रशाम्यति च फेनः प्रसादम् आपद्यते स्नेहः। यथा सों च गन्धवर्णरसोत्पत्तिः संवर्धते भैषज्यम् अङ्गुलिभ्यां मृद्यमाणम् मृदु अनतिदारुणम् अणङ्गुलिग्राही च इति। स कालस्तस्य अवतारणाय ततस्तम् अवतार्य शीतिभूतं हतेन
वाससा परिपूय शुचौ दृढे कलशे समासिच्य पिधानेन पिधाय शुक्लेन वस्त्रपट्टेन अवच्छाद्य सूत्रेण सुबद्धं सुनिगुप्तं निधापयेत् ततो अस्मै मात्रां प्रयच्छेत प्राणाय तेन साधु विरिच्यते सम्यक् उपहृतदोषस्य चाणुपूर्वी यथोक्ता ततश्च एनम् अनुवासयेद् अनुवासनकाले एतेन एव च पाकविधिना सर्षप अतसि करञ्ज कोशातकी स्नेहा अनुपकल्प्य पाययेत् सर्वविशेषाणां वेक्ष्यमाणः तेनागदो भवति। एवं द्वयानां श्लेष्मपुरुषसम्भवानां कृमीणां समुत्थानसंस्थान वर्णनाम प्रभाव चिकित्सित विशेषव्याख्यातः सामान्यतः विशेषस्तस्तु स्वल्पमात्राम् आस्थापन अनुवासन अनुलोम हरणभूयिष्ठं तेषु एव औषधेषु पुरीषजानां कृमीणां चिकित्सितं कर्तव्यं मात्राधिकं पुनः शिरोविरेचन वमन उपशमन भूयिष्ठं तेषु एव औषधेषु श्लेष्मजानां कृमीणां चिकित्सितं कार्यम् इति एष कृमिघ्नो भेषज विधिरनुव्याख्यातो भवति तम अनुत्तिष्ठता यथा स्वं हेतुवर्जने प्रवेदितव्यं यथोद्देशम् एवमिदं कृमिकोष्ठचिकित्सितं यथावद् अनुव्याख्यातं भवन्ति चात्र अपकर्षणम् एव आदौ कृमीणां भेषजं स्मृतं ततो विघातः प्रकृतेर्निदानस्य च वर्जनम् अयमेव विकाराणां सर्वेषाम् अपि निग्रहे विधिर्दृष्टस्त्रिधायोऽयं कृमिन् उद्दिश्य कीर्तितः संशोधनं संशमनं निदानस्य च वर्जनम् एतावद्भिषजाकार्यं रोगे यथा विधि तत्र श्लोको व्याधितौ पुरुषौ ज्ञाज्ञौ भिषजौ सप्रयोजनौ विंशतिः कृमयस्तेषां हेत्वादि सप्तको गणः उक्तो व्याधितरूपीये विमाने परमर्षिणा शिष्यसम्बोधनार्थाय व्याधिप्रशमनाय च इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने व्याधितरूपीयं विमानं नाम सप्तमोऽध्यायः। आतुरक्षास्तोत्रम् कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां नागापिशाचगन्धर्वाः पितरो यक्षराक्षसाः अपि द्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वां ते नमस्कृताः पान्तु त्वान् मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वे च सागराः अग्नि रक्षतु ते जिह्वा प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्य अभिरक्षतु प्रद्यां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तवरैतस्त्वप्यायन्त्यापो रोमाणि औषधयस्तथा आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरशिरः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि। धन्यवाद।